व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकऋचिरे पुण्डरीकेन षण्णः अम्लानश्रीरमृतवृषदैरंशवत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। एतस्मिन् संस्कृत शौर्यम् इति पटले अवलोकयन्तः समुपस्थिताः विद्वांसः समेऽपि जिज्ञासवः छात्राः उपस्थिताः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः भवतां समेषाम् एतस्मिन् महाभाष्य व्याख्याने स्वागतं वर्तते। यस्तने चत्वारि इति प्रतीकमादाय मन्त्रद्वयस्य व्याख्यानं महाभाष्यरीत्या विहितमासीत्। अद्य उतत्वः इति विषये चिन्तनं भविष्यति। उतत्वः इत्यपि मंत्र एव। उतत्वः पश्यन् न ददर्श वाचो मुतत्वः शृण्वन् न शृणोत्येनाम् उतो त्वस्मै तन्वं विसस्रे जायेव पत्य उशति सुवासः इति मंत्र भवति। एतस्य मंत्रस्य व्याख्यानं वैयाकरणरीत्या भगवता पतंजलिना विहितमस्ति। तत्र उत शब्दः त्व शब्दः उत शब्दः अपि अर्थे वर्तते। त्व शब्दः यः वर्तते सः अन्यार्थः। त्वत्व नेम समसिम इति सर्वदादि प्रकरणे त्वत् शब्दः और त्व शब्दः इति शब्दद्वयम् आगतम्। उभयपि शब्दौ अन्यार्थौ भवतः। अपि अन्यः एव रूपेण अन्यः एकः क्व एते सर्वे पर्यायवाचिनः शब्दाः सन्ति। पश्यन् न ददर्श वाच्यम् एवमेव अन्यत्रापि उतत्व इत्यत्रापि उत शब्दस्य अपि अर्थः त्व शब्दस्य अन्यर्थः। अत्र पूर्वार्धे अवैयाकरण विषये कथितं वर्तते, उत्तरार्धे वैयाकरण विषये कथितं वर्तते इति भेदः अस्ति। अवैयाकरण विषये भगवान् भाष्यकारः प्रतिपादयति अपि खल्वेकः पश्यन् न पश्यति अपि खल्वेकः शृण्वन् न शृणोति एनाम् इति अविद्वांसम् आह अर्थम् इति तैः प्रतिपादितम्। तत्र अपि खल्वेकः पश्यन् न पश्यति इत्यत्र पश्यन् अपि न पश्यति इत्यत्र अपि शब्दस्य अत्र योगः करणीयः। अपि खल्वेकः पश्यन् न पश्यत्यत्र अपि शब्दस्य पूर्वम् उल्लेखं न कृत्वा खल्वेकः पश्यन् अपि न पश्यति एव रूपेण तत्र अपि शब्दस्य योजना करणीया। एके इति शब्दः अत्र दत्तः वर्तते, सः अन्यार्थकः। यथा पूर्वमस्माभिः उक्तं यत् त्व शब्दः एकः शब्दः अन्यः शब्दः एते सर्वे पर्यायिनः भवन्ति। अत्र एकः यः अवैयाकरणः यः व्याकरणं नाधीतवान् एवं भूता यः वर्तते सः खलु निश्चयेन शब्दं पश्यन् अपि न पश्यति। अर्थात शब्दं पश्यति, साक्षात्कारं करोति, तत्तु उच्चरितं शब्दं कर्णाभ्यां गृह्णाति, किन्तु तस्य शब्दस्य कः अर्थः इति विषये स नैव जानाति इति कृत्वा न पश्यति। अर्थात अर्थतः तस्य साक्षात्कारं नैव विदधाति।
अत्र पश्यन् शब्द इत्यस्य यद्यपि शब्दस्य तत्र चक्षुरेन्द्रिय ग्राह्यता न भवति, कर्णेन्द्रिय ग्राह्यता भवति, अतः पश्यन् इति शब्दस्य प्रयोगः अत्र कथं विहितः भाष्यकारेण अथवा तत्र मन्त्रकारेण मन्त्रे कथं विहितः वर्तते, एतस्य तात्पर्यम् इदमेव अस्ति यत् अत्र पश्यन् इति शब्दस्य ज्ञानकरण, यतोहि दृशधातुः दृशिर्प्रेक्षणे इति वर्तते, प्रेक्षणं ज्ञानमपि कथ्यते, अस्माद् हेतोः तस्य ज्ञानं कुर्वन्नपि तस्य ज्ञानं न करोति, अर्थात् शब्दतः ज्ञानं भवति तस्य, किन्तु अर्थतः तस्य ज्ञानं न भवति, कृत्वा पश्यन्नपि न पश्यति इति तस्य तात्पर्यं भवति। अपि च अत्र पश्यन् न ददर्श इति लिखितं वर्तते। पश्यन् न ददर्श वाचं ददर्श इति लिट् लकारस्य रूपम्, पश्यन् इति शत्रुप्रत्ययान्तस्य रूपम्। अत्रापि विचारः करणीयः यत् किम् एतस्य तात्पर्यम्, किं पारोक्षम् अत्र आगच्छति वा चेत् पारोक्षति यः पश्यति स एव न ददर्श न पश्यति, यद्यपि भाष्यकारः एतस्य अर्थं यत् ददाति पश्यन् न पश्यति इति, मन्त्रे तावत् पश्यन् न ददर्श इति उच्यते। कथमिति अत्रापि कश्चन विचारः भवति। कः विचारः सः? यतोहि अयं मन्त्रः वेदे तावत् एकं सूत्रं वर्तते, व्यत्ययो बहुलम्, अत्र लकारस्य व्यत्ययः, अर्थात् लट् लकारस्य स्थाने तत्र तावत् लिट् लकारस्य व्यत्ययः स्यात्। अत्र किं कथनीयमस्ति? पश्यति इति, किन्तु पश्यति इत्यस्थाने ददर्श इति कथनं वर्तते लकारस्य व्यत्ययत्वात्। तत्र लकारस्य व्यत्ययः, लट् लकारस्य स्थाने लिट् लकारस्य प्रयोगः कृतः वर्तते, अयमेव व्यत्ययः वर्तते। अतएव पश्यन् न पश्यति, पश्यन् न पश्यति इति भाष्ये तथा व्याख्यानं संजातम्। शृण्वन् न शृणोति एनाम्, एनाम् वाचम्, यद्यपि शृणोति कर्णेन्द्रियेण या कर्णेन्द्रियेण तस्य गृह्णं करोति, किन्तु न शृणोति। न शृणोति अर्थात् तस्य शब्दस्य तस्याः वाचः यत् मुख्यं तात्पर्यं तत् तात्पर्यं न गृह्णाति इत्यर्थः इति एतस्य मुख्यं तात्पर्यम् आगच्छति। एवं शृणोति, शृण्वन् अपि न शृणोति। एतस्य तात्पर्यम् इत्थं वर्तते, यः व्याकरणं सम्यक् अधीतवान्, अधीते वा गुरोः सन्निकटे सः सम्यक्तया शब्दानां रहस्यं वेत्ति। फलतः यदा शब्दं शृणोति, शब्दस्य ज्ञानं वा करोति, तो न केवलं शब्दं ज्ञात्वा तुष्यति, शब्दं श्रुत्वा तुष्यति, अपितु गुरोः सकाशात् तस्य किं शब्दस्य तात्पर्यं, कश्चार्थः, का च व्युत्पत्तिः इति विषयेऽपि सम्यक् जानाति, ज्ञानाय तथा प्रयतते। अतः तस्य विषये सम्यक् ज्ञानस्य तस्य सत्वात् सः पश्यन्नपि न पश्यति इति नियमः तस्य कृते न संयुक्तः भवति। एवमेव शृण्वन्नपि शृणोति इत्यस्य भी तात्पर्यं, यद्यपि सः आकर्णयति, किन्तु यः तस्य शब्दस्य आकर्णितः यः शब्दः, तस्य यः मुख्यः तात्पर्यार्थः, सः तात्पर्यार्थः तेन न अवबुध्यते, न सम्यक् ज्ञायते।
अतएव श्रुत्वापि न शृणोति इति तात्पर्यम् आगच्छति। तो भगवतां वैयाकरणस्य कृते किं भवति, किं वैयाकरणः कर्तुमर्हति? तत्रोच्यते उतो त्वस्मै तन्वं विसस्रे जायेव पत्य उशति सुवास। उतः अपि तु उतो इति लिखितं वर्तते। अत्र उत उ इति निपात समुदाय, उ निश्चयेन उत अपि, अत्र एव रूपेण तत्र कथनं करणीयम्। अर्थात अन्यस्मै वैयाकरणाय अपि उ निश्चयेन तन्वं विसस्रे। तन्वम् अर्थात तनु, विसस्रेणां विवृणुते। कथं विवृणुते? जाया पत्ये उशति जाया इव। तो पत्ये सुवासा उशति जाया इव तन्वं विसस्रे। यथा तत्र कस्यचित् जनस्य धर्मपत्नी वर्तते, सा तत्र रजोदर्शनानन्तरं यदा स्नात्वा पत्युः समीपमागच्छति तदा स्वकीयं सर्वस्वमपि तस्मै अर्पयति। एवं रूपेण यः वैयाकरणः तस्य समक्षं वाण्याः यत् रूपं वर्तते, प्रकृतिरूपं, प्रत्ययरूपं, तत्रापि ये आगमाः आदेशाः, तेषां सर्वेषां यत् स्वरूपं वर्तते तात्विकं, तत् सर्वं वैयाकरणसमक्षं वाणी तत्र विवृणुते। यतो हि वाण्याः स्वरूपं किमस्ति? वाण्याः स्वरूपम् अस्ति तस्य प्रकृतिः का वर्तते, तस्य प्रत्ययः कः वर्तते, कस्मिन् अर्थे सः प्रत्ययः तस्मात् शब्दात् तस्याः प्रकृतेः विधीयते, अथ च तत्र कश्चन आगमो वा भवति, आदेशो वा भवति इति सर्वं ज्ञानं वैयाकरणस्य भवति। व्याकरणज्ञानेन एतदेव तन्वाः तत्र विसर्जनं, तस्य तत्र समर्पणम्। अतएव उतो तस्मै, उतः अन्यस्मै वैयाकरणाय अपि उ निश्चयेन या वाणी भवति सा तन्वं विसस्रे, स्वकीयं स्वरूपं ब्रुवृणुते इत्यर्थः। कथं? जायेव पत्ये उशति सुवासः। उशति नाम तत्र पत्ये कामायमाना, सुवासाः इत्यत्र सुन्दरवस्त्राभिवर्णभूषिता। तद् यथा जाया इव पत्ये कामायमाना सुवासाः स्वम् आत्मानं ब्रुवृणुते। स्वम् आत्मानं ब्रुवृणुते अर्थात स्वकीयं यत् स्वरूपं वर्तते तत्सर्वं स्वरूपं पत्ये समर्पयति। यथा काचन धर्मपत्नी एवं रूपेण तत्र या वाणी वर्तते, एवं वाग्विदे स्वात्मानं ब्रुवृणुते। एवं वाणी अपि तत्र यः वैयाकरणः तस्य समक्षं स्वकीयं यत् स्वरूपं वर्तते तस्माभिः प्रतिपाद्यं किं तस्य वाण्याः स्वरूपं, तस्य स्वरूपं सम्यक्तया समर्पयति। अर्थात् स्वकीयं सर्वमपि रहस्यं वैयाकरणाय तत्र कथयति सम्यक् रूपेण। यः यतो हि सः जानाति सम्यक्। एवं रूपेण भगवान् भाष्यकारः कथयन्ति वाङ्नो विवृणुयात् आत्मानम् इत्यध्येयं व्याकरणम्। अर्थात् वाण्याः यत् किमपि रहस्यं द्विविधम्। किं द्विविधं रहस्यं वर्तते? प्रथमं रहस्यं वर्तते शब्दसाधुत्वरूपम्, द्वितीयं रहस्यं वर्तते तस्य अर्थस्वरूपम्। तो शब्दस्वरूपस्यपि ज्ञानं सम्यक् स्यात्, अर्थस्वरूपस्यापि सम्यक् ज्ञानं स्यात्। कस्मिन् कस्मिन् अर्थे सः शब्दः प्रयुज्यते, का च तस्य शब्दस्य व्युत्पत्तिः,
उभयोः ज्ञानं वैयाकरणस्यैव भवति, अन्ये तादृशं ज्ञानं न कर्तुमर्हन्ति इति कृत्वा व्याकरणाध्ययनं करणे वाङ्नो विरुण्यात् आत्मनो, अर्थात् वाण्याः यत् प्रकृतिस्वरूपं वर्तते, प्रत्ययस्वरूपं वर्तते, शब्दस्य या व्युत्पत्तिस्वरूपं वर्तते, अर्थस्य यत्र यस्मिन् यस्मिन् अर्थे तत्शब्दस्य प्रयोगः भवति, केन रूपेण प्रयोगः करणीयः, तत्र यः प्रयोगः वर्तते सः प्रयोगः किं तत्र अविधया तस्य अर्थः ज्ञायते, लक्षणया वा ज्ञायते, व्यञ्जनया वा ज्ञायते, कया रीत्या तस्य प्रयोगः भवितुमर्हति इति सर्वं वैयाकरणः वेत्ति। अस्माद् हेतोः शब्दस्य एवं भूतस्य स्वरूपस्य परिज्ञानाय व्याकरणस्य अध्ययनं करणीयम् इति प्रतिपादयति भगवान् भाष्यकारः। अपरमपि प्रयोजनम् अत्र विद्यते। सक्तुमिव सक्तुमिव इत्यतिभिः अयमपि मन्त्रः एव। सक्तुमिव इति तस्य प्रतीकमादाय एतस्य व्याख्यानमत्र भवति। सक्तुमिव तितौना पुनन्तो यत्र विधीरा मनसा वाचमक्रत, अत्रा सखायः सख्यानि जानते, भद्रैषां लक्ष्मीर्निहिताधिवाची। सक्तुमिव, सक्तु विषये प्रायः समेपि जानन्ति जनाः। सक्तुः कः? तो सक्तुः प्रायः उत्तरभारते, मध्यभारते किंवा सर्वेपि भारते सक्तु शब्दस्य प्रयोगः भवति किल। तो सक्तुः सचतेर दुर्धावो भवति, कसतेर्वा विपरीताद् विकसितो भवति इति भाष्यकारः एतस्य व्याख्याने कथयति। अर्थात् शच धातोरपि सक्तु शब्दः भवितुमर्हति। कस धातोः यदा तत्र सक्तु शब्दस्य व्युत्पत्तिः क्रियते तदा तत्र वर्णविपर्ययः भवति। अर्थात् तत्रापि वर्णविपर्ययः सति सक् इति भवति, तेन सक्तु शब्दः निष्पद्यते। अत्र सच धातोः वा अथवा कस धातोः वा तुल् प्रत्यये कृते सति तत्र सक्तु शब्दः निष्पद्यते। अतएव सचतेर दुर्धावो भवति। सचतेर दुर्धावो भवति। दुर्धाव इत्यस्य किं नाम? दुःशोध। अर्थात् सक्तु निर्माण विषयेपि तत्र महान् प्रयत्नः भवति। यतो हि तत्र सक्तु निर्माणाय चणकम् एवं भूतादि तत्र यानि अन्नानि सन्ति तानि अधीयन्ते, तत्र महान् प्रयत्नः भवति। तेन तत्र शोधनेन तस्य यतैव दुःशोध इति कथितं वर्तते। तत्र कैयटः कथयति दुर्धावः दुःशोधः इति। अर्थात् तस्य शोधने महान् प्रयत्नः कश्चन भवति। अतएव वाण्याः शोधनेऽपि कश्चन महान् प्रयत्नः भवति। अतएव सक्तुमिव तितौनः पुनन्तो, यथा तितौना इत्यत्र चालिनी इति अर्थः भवति, लोके प्रसिद्धः वर्तते। तितौना तत्तौना सक्तोः तुषाद्यपनीयते। एवमेव तत्र व्याकरणेनापि शब्दानां शोधनं भवति। ये अपशब्दाः भवन्ति तेषां शोधनं क्रियते व्याकरणेन। अयं शब्दः साधुर्वा असाधुर्वा एतस्य ज्ञानं कथं भवितुमर्हेत् व्याकरणं विना। अपि च प्रयोग विषयेऽपि तथा। एतस्य प्रयोगः भवति न वा भवति, एतस्मिन् विषये विचारः भवति। यतो हि व्याकरणस्य सिद्धान्तः प्रयुक्तानाम् अन्वाख्यानं न प्रयुक्तानां। ये शब्दाः शिष्टैः वेदे शास्त्रे वा प्रयुक्ताः सन्ति तेषामेव अन्वाख्यानं व्याकरणं विदधाति। ये च शब्दाः प्रयुक्ताः न सन्ति तेषां व्याख्यानं न विदधाति। यथा वच धातोः तत्र प्रथम पुरुष बहुवचने वचन्ति इति रूपं तत्र प्रसिद्धं नास्ति, प्रयुक्तं नास्ति। यद्यपि व्याकरणशास्त्रेण तस्य अन्वाख्यानं भवितुमर्हति, किन्तु तथापि अन्वाख्यानं न क्रियते, प्रयोगाभावात्। एवमेव तत्र प्रयोगेण शब्दानां तत्र साधुशब्दानां तेषां स्वरूपं स्थाप्यते व्याकरणेन।
अतएव अत्र लिखितं वर्तते भाष्यकारेण सचतेर्दुर्धावो भवति कसतेर विपरीतात् वा विकसितो भवति। अर्थद्वयं शक्ति शब्दस्य आय सच धातो तत्र दुर्धावः इत्यर्थः अर्थात् दुःखेन प्रयत्नेन तस्य संशोधनं क्रियते शब्दानां कथम अयम् अपशब्दः कथम अयं साधु शब्दः एतस्य ज्ञानं क्रियते। विकसितो वा भवति विकसितो भवति इत्यस्य किं तात्पर्यम् तस्य शब्दस्य स्वरूपं व्याकरणद्वारा यदा प्रकृतिप्रत्याभ्याम् अस्माभिः ज्ञानं क्रियते तस्य स्वरूपम् अर्थो वा सम्यक् स्फुटति अस्माद्धेतोः विकसितो भवति इत्यस्य तात्पर्यं भवति। तितौ परिपवनं भवति तितौ इति चालने यस्य विषये पूर्वम् अस्माभिः उक्तमासीत् तो तितौ तस्य परिपवनं तत्र परिचालने तस्य परिशुद्धिः क्रियते। परिशुद्धिः कदा भवति दोषाणाम् अपनयनम् अथ च तत्र गुणानाम् आधानम् एवमेव तत्र परिपवनं क्रियते। एवं गुणाधानं दोषाणां परिमार्जनं तेषाम् अपनयनं वा एतदपि तितौ इति भवति। यदा तत्र गोधूमचूर्णस्य परिचालनेन चालन्या किं क्रियते अस्माभिः यत्र तत्र दूषकतत्त्वं भवति तस्य अपनयनं क्रियते यस्य तस्य साधुतत्त्वं भवति तस्य स्थापनं क्रियते। एवमेव अत्रापि यथा व्याकरणशास्त्रेण ये अपशब्दाः सन्ति तेषां परिमार्जनं क्रियते अयं शब्दः एतस्य व्युत्पत्तिः न भवितुमर्हति इति कृत्वा सः शब्दः तत्र दूरीक्रियते। यश्च साधुशब्दः तस्य सम्यक् व्युत्पत्तिः क्रियते एवं रूपेण तादृशं स्वरूपम् आगच्छति। अतएव ततवद्वा तुन्नवद्वा इति तत्र लिखितं। तो तद्वद्वा तुन्नवद्वा एतस्य किं तात्पर्यम् अत्र ततवद्वा अर्थात तस्य शब्दस्य तत्र विस्तारः भवति। तुन्नवद्वात् कथं विस्तारः भवितुमर्हति यतो हि यः तितौ शब्दस्य स्वरूपद्वयम् एकः पुल्लिङ्गः एकः नपुंसकलिङ्गः। अत्र तितौ शब्दः भाष्ये तत्र नपुंसकलिङ्गत्वेन प्रयुक्तः वर्तते। अस्मात् तत्र भाष्यकार तितौ परिपवनं भवति। तितौ यत्रापि एवमेव ततः तदवद्वात् तुन्नवद्वा इति कथनेन ततः तदवत् तुन्नवत् एवं रूपेण तस्य नपुंसकत्वं सूचयति। तो तद्वत् अर्थात् तत्र विस्तारयुक्तं स्वरूपम् अर्थात् बृहत् स्वरूपं वर्तते। यतो हि अल्पस्वरूपं स्यात् चेत् तर्हि तस्य परिचालनं सम्यक्तया न भवितुमर्हति इति कृत्वा तद्वत् इति कथितं वर्तते। एवमेव तुन्नवत् बहुछिद्रं वर्तते। छिद्र अल्पानि छिद्राणि चेत् स्युः तर्हि तेषां तत्र गोधूमचूर्णादीनां तत्र सम्यक्तया परिपवनं न भवितुमर्हति इति कृत्वा बहुछिद्रवत् एतस्यापि विग्रहः अत्र दत्तः वर्तते। स्वरूपम् अर्थः विचारितः वर्तते। धीराः के भवन्ति धीराः तु कश्चन यः धीं बुद्धिं सम्यक्तया राति आददाति जनान् सः धीरः। धीं बुद्धिं राति आददाति सम्यक्तया असौ धीरः। अथवा यः धैर्यशाली यः अन्यस्मै बुद्धिं ददाति तो तस्मिन् तु बुद्धिः स्यादेव। धारणाशक्तिरपि धीरः। धैर्यं धीरः तत्र धारणा तत्र धैर्यवान् अपि। यः धैर्यवान् कः भवति यस्य आत्मबलं सम्यक् भवति स एव धैर्यवान् भवति। कस्य आत्मबलं सम्यक् स्यात् शब्द विचारे वैयाकरणः एव धैर्यवान् भवितुमर्हति। अन्ये तु शब्द विचारे पलायन्ते। कथमिति चेत् शब्दस्य तात्विक स्वरूपस्य ज्ञानाभावात् इति कृत्वा तेषां पलायनं भवति। एते कथयन्ति एते शब्दाः कथं भूताः कास्य व्युत्पत्तिः कस्मिन् अर्थे एते प्रयुक्तव्याः भवन्ति इति विषये ते सम्यक् नैव ज्ञातुमर्हन्ति। अतएव अस्माकं तत्र भारतवर्षे ये संस्कृतं पठन्ति समेऽपि व्याकरणम् अवश्यमेव पठन्ति। भवतु नाम अनन्तरं ते केचन नैयायिकाः भवन्तु वा केचन तत्र मीमांसकाः वा भवन्तु केचन तत्र दार्शनिकाः वा भवन्तु आलङ्कारिकाः भवन्तु किन्तु पूर्वं सर्वे वैयाकरणाः भवन्तु। व्याकरणं विना न कस्यापि शास्त्रस्य सम्यक्तया ज्ञानं भवति इति कृत्वा पूर्वं सर्वे वैयाकरणाः एव व्याकरणमधीत्येव
अन्येषु शास्त्रेषु तत्र तेषां प्रवेशः भवति। अतएव व्याकरणमधीत्य समेषां तत्र सर्वेषां शब्दानां तत्र ज्ञाने प्रवृत्तिर्भवति इति कृत्वा सर्वे वैयाकरणाः पूर्वम् इति अतएव तत्र तादृशं प्रतिपादनं भाष्यकारेणापि विहितम्। तो एवं धीराः ध्यानवन्तः ध्यानवन्तः इत्यर्थः तत्र भाष्यकारेण विहितः। ध्यानवन्त इत्यस्य किं तात्पर्यम्? धीराः तत्रापि धीराः वैयाकरणः इत्येव अर्थः तस्य भाष्यकारः कुर्यात्। यथा तत्र कैयटेन धीरा इति वैयाकरणः इति एवं रूपेण तस्य प्रतिपादनं तेन कृतं वर्तते। वस्तुतः धीरा ध्यानवन्तः इत्यस्य तात्पर्यं भवति ये सम्यक्तया तस्य विषये बुद्ध्या विचारं कुर्वन्ति, तत्र आलस्यं नास्ति तस्य विचारे इति कृत्वा धीराः धीरवन्तः ध्यानवन्तः इति। मनसा वाचमकृतो एतस्य किं तात्पर्यं? मनसा अत्र भाष्यकारेण मनसा प्रज्ञानेन वाचम् अकृवन् अकृषत्। तत्र प्रज्ञानेन मनसा इत्यस्य प्रज्ञानेन इति अर्थः कथं स्यात्? मन्यते ज्ञायते वस्तुतत्त्वम् अनेन तन्मनः तद्ज्ञानं ज्ञायते वस्तु अनेन तद्ज्ञानम्। एवं अत्र मन धातु मन अवबोधने इति धातु। तो मन धातु यद्यपि मनसः ग्रहणं भवति तत्र मनः मनसि शब्दस्य व्युत्पत्तेः सत्त्वात् किन्तु यदा एवं रूपेण व्युत्पत्तिः कृता मनशब्देन ज्ञानस्यापि ग्रहणं भवितुमर्हेत् इत्येव तत्र मनसा प्रज्ञानेन। अत्र अतएव तत्र मन बोधने इति नास्ति, मन अवबोधने इति धातुर्वर्तते। अवबोधनानां प्रज्ञानम्। तो मन धातोः प्रज्ञानम् इत्यर्थमादायैव भाष्यकारेण मनसा प्रज्ञानेन एवं रूपेण उक्तम्। अर्थात् विशिष्ट बुद्ध्या। यतोहि सामान्य बुद्ध्या वाचः तत्र तस्य स्वरूप विधानं न भवितुमर्हति, तस्य कर्षणं न भवितुमर्हति। अतएव वाचम् अकृत। अकृत इति क्री धातोः तत्र लुङ्लकारस्य रूपं वेदे भवति। अर्थात् मन्त्रे एवं तत्र यत् सूत्रं वर्तते मन्त्रेघः स्वहरणस् इत्यादि सूत्रेण अत्र तत्र लेर् तत्र च्लेः लुकि सति तत्र अकृत इति रूपं निष्पद्यते। तस्य अकृषत एव रूपेण तत्र दत्तं वर्तते। एवं अत्र सखायः सख्यानि जानते। सखायः सखायः इत्यस्य किं तात्पर्यम्? वयं प्रायः सखा सखायो सखाय रूपेण सखा इति शब्दस्य तत्र यत्र बहवः सखायः मित्राणि सन्ति तस्य कृते सखाय इति शब्दस्य प्रयोगः भवति। तत्र कैयटः तत्र सखायस्य तादृशं रूपं नास्ति, अपि तु सखायः समानख्यातयः। भेदग्रहणस्य निवृत्तत्वात् सर्वमेकम् इति मन्यन्ते। तो समानख्यातयः अर्थात् समाना ख्यातिः बुद्धिः येषां ते समानख्यातयः। येषां तत्र समाना बुद्धिः अर्थात् समेऽपि वैयाकरणा भवन्ति, समेऽपि तस्य विषये सम्यक्तया विचारयन्ति ये धीराः ध्यानवन्तः वैयाकरणाः सन्ति ते सख्यानि जानते। सख्यानि इत्यत्र सायुज्यानि। सायुज्यानि यतो हि सायुज्यं कः प्राप्नोति? यः वैयाकरणः। सर्वे तत्र सायुज्यं न प्राप्नुमर्हन्ति, वैयाकरण एव सायुज्यं प्रास्ति। अतएव तत्र अर्थप्रवृत्तत्वानां शब्द एव निबन्धनं तत्त्वावबोधः शब्दान्नास्ति व्याकरणादृते। एवं रूपेण तत्र ब्रह्मकाण्डेऽपि प्रतिपादितम् आचार्यैः। तो शब्दज्ञानाय प्रयत्नः यः सम्यक् करोति स एव सायुज्यं प्राप्नोतु। सख्यानि जानते सायुज्यं प्राप्नुवन्ते। यथा सायुज्यं कथं भूतं सायुज्यं भवितुमर्हति, कया रीत्या भवितुमर्हति एतस्य विषये तेषां ज्ञानं भवति। यदा ते सम्यक्तया वाण्याः स्वरूपं जानन्ति तत्र विकृताः अथ च ये शब्दाः तादृशाः तत्र अपशब्दाः तान् तत्र अपनीय ये साधु शब्दाः तेषां सम्यक्तया ये जानन्ति। तो सायुज्यानि
जानते इति सायुज्यानि जानते इति लिखितं वर्तते जानात एवं तो क्व एतस्य प्रश्नः भवति तो क्व य एष दुर्गः मार्गः एकगम्यः वाग्विषयः तो क्व सायुज्यानि जानते तो यह एष दुर्गः मार्ग दुर्गः नाम दुःखेन गम्यः दुर्गः अर्थात अतिशय प्रयत्नेन येन मार्गेण वयं गन्तुमर्हामः सः मार्गः दुर्गः मार्गः अथवा स्थानमपि दुर्गः भवति तो एक दुर्गः मार्गते मार्गस्य विशेषणं दुर्गः इति दत्तः दुःखेन गम्यः दुःखेन गम्यते यस्मिन् असौ दुर्गः मार्गः अत्र डा प्रत्ययः तो एष दुर्गः मार्गः कथं दुर्गः मार्गः एकगम्यः एकेनैव तत्र गन्तुमर्हते अनेन न गन्तुं तत्र बहुभिः न गन्तुं शक्यते एवं भूतः कश्चन मार्गः एकगम्यः तस्य किं तात्पर्यं ज्ञानेनैव प्राप्यः अर्थात शब्द ज्ञानाधिकारी यः वर्तते शब्दस्य सम्यक् स्वरूपं जानाति स एव तस्मिन् मार्गे गन्तुमर्हति कश्चिदन्यः न एकगम्यः कथं भूतः सः मार्गः एकगम्यः वाग्विषयः यः मार्गः तो वाचः विषयः इति वाग्विषयः यः मार्गः स एकगम्यः केवलं ज्ञानिना एव तस्सः मार्गः तत्र गन्तुं शक्यते अन्येन गन्तुं तो कः पुनः एवं भूतः यः तत्र गन्तुमर्हति के पुनस्ते भगवान भाष्यकारः कथयति वैयाकरणाः एव तत्र तस्मिन् मार्गे गन्तुमर्हन्ति उत एतत् कथमेते गन्तुमर्हन्ति भद्रैषां लक्ष्मीर्निहिताधिवाची येषां हृदि भद्रा लक्ष्मीः भद्रा नाम कल्याणकारिण्या लक्ष्मीः सा लक्ष्मीः तेषां वाचि तेषां निहित लक्ष्मीः अधिवाचि निहिता अर्थात तेषां बुद्धौ तेषां वाण्यां सम्यक्तया निहिता भवति स्थापिता भवति एवं कृत्वा तयेव गन्तुमर्हन्ति सा वाणी कथं भूता वाग्विषया इति तत्र पूर्वं लिखितम् आसीत् अत्र अधिवाचि इति लिखितं वर्तते सा वेदरूपा एव वाणी वर्तते अतएव तस्य स्वरूपं तत्र वेदान्ते सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि रूपेण तत्र प्रतिपादितं वर्तते तो येषां वाचि भद्रा लक्ष्मीः निहिता भवति येषां वाचि येषां वाण्यां सा भद्रा लक्ष्मीः कल्याणकारिणी या लक्ष्मी भवति सा लक्ष्मी वाणी तेषां वाण्यां सा तत्र सा निहिता भवति स्थापिता भवति कथं सा लक्ष्मी इति तस्याः विशेषणं वाण्यः वर्तते लक्ष्मीः लक्षणात् भासनात् परिवृढा भवति लक्ष्मीः लक्षणात् इत्यस्य किं तात्पर्यम् तो लक्षणात् इत्यस्य तत्र परमार्थ संबित स्वरूपा लक्षणा तस्य स्वरूपं वर्तते परमार्थ संबित लक्षणा एव अत्र लक्षण स्वरूपम् लक्ष्मीः लक्षणात् संबित स्वरूपस्य स्थापितत्वात् परमार्थ संबित लक्षणा एव तत्र लक्ष्म्याः स्वरूपं वर्तते परमार्थ ब्रह्म मात्र विषय अखंड रूपार्थ सा अतएव भासनात् यतो हि सर्वत्र प्रकाशते अर्थ प्रकाशनद्वारा अतएव परिवृढा भवति सा तत्र स्थिता भवति तस्मिन् वैयाकरणे मनसि अतएव तत्र सा लक्ष्मी या लक्षणात् भासनात् परिवृढा भवति अस्माकमपि बुद्धौ भवेत् अस्माकौ अपि स्यात् एतदर्थं व्याकरणस्य अध्ययनम् अस्माभिः करणीयम् अतएव तत्र ब्रह्मबुद्धिर्वैयाकरणानाम् इत्यपि प्रतिपादितं वर्तते तो ये शास्त्रतः प्रकृति प्रत्यय विभागेन साधु शब्दान् ज्ञात्वा शास्त्रार्थ ध्यानवन्तः मनसा ज्ञानेन वाचम् असाधुभ्यः पृथक् कृतवन्तः ते तज्ज्ञान पूर्वकैः
साधु शब्द प्रयोगैः लब्धान्तः करणशुद्धयः सन्ति अत्र य एष दुर्गः मार्गः ब्रह्मरूपः तत्रात्मना स समानख्यातः ते वैयाकरणाः सायुज्यं प्राप्नुवन्ति एतदेव तात्पर्यम् आगच्छति। अर्थात् यः मोक्षमार्गः वर्तते सः वैयाकरणानां कृते शब्दज्ञानेन प्राप्यते इति तस्य तात्पर्यम्। अपरं प्रयोजनमत्र दत्तं वर्तते सारस्वतीम्। सारस्वतीम् इति प्रयोजनस्य तात्पर्यम् अत्र आचार्यैः भाष्यकारैः अत्र स्थाप्यते। याज्ञिकाः पठन्ति आहिताग्निः अपशब्दं प्रयुज्य प्रायश्चित्तीयां सारस्वतीम् इष्टिं निर्वपेत् इति। प्रायश्चित्तीया मा भूम इत्यध्येयं व्याकरणम्। आहिताग्निः इति शब्दः अत्र दत्तः वर्तते। विवाहस्य अनन्तरं यत् चतुर्थी कर्म भवति, चतुर्थी कर्मणः अनन्तरं तत्र आहिताग्निः भवति गृहस्थः, विशेषतः ब्राह्मणाः क्षत्रियाः, क्वचित् तत्र वैश्याः अपि तथा कुर्वन्ति, किन्तु सामान्यरूपे ब्राह्मणानां कृते आहिताग्निः तत्र स्थितिः भवति। सः तत्र दक्षिणाग्निः गार्हपत्याग्निः एवं रूपेण अग्नित्रयस्य स्थापनं भवति। एका अग्निशाला एव भवति तत्र। अधुना तु मन्ये तत्र कश्चन भवेत्, प्रायः तत्र आहिताग्नीनाम् अभावः एव तिष्ठति सर्वत्र। तथापि भारते एवं भूताः जनाः सन्ति ये आहिताग्नयः वर्तन्ते, विशेषतः दक्षिणक्षेत्रे कुत्रापि वाराणस्यां कश्चन एकः वर्तते यः आहिताग्निः भवति। तो एवं यः आहिताग्निः सः अपशब्दं प्रयुज्य प्रायश्चित्तीयां सारस्वतीम् इष्टिं निर्वपेत् इति मीमांसायां प्रतिपादितं वर्तते। यतो हि यज्ञे तत्र अपभाषणं नैव कुर्वयात्। यज्ञे नानृतं वदेत् इत्यपि। अन्यत्र तु कथञ्चित् तत्र यद्यपि अनृतकथनं सर्वत्रैव दोष करणमरस् वर्तते, पापोत्पादकं भवति, नानृतं वदेत् इति तत्र विधिरपि वर्तते। सत्यं वद नानृतम् एवं रूपेण तत्र उपदेशः कश्चन आचार्यैः क्रियते। तथापि यः आहिताग्निः भवति तस्य यागकरणवेलायां कथमपि अपशब्दाः तस्य मुखात् न निस्सरन्ति इति कृत्वा तत्र प्रयत्नेन तथा करणीयम्। चेत् कदाचित् अनवधानतया अपशब्दाः मुखात् निस्सरन्ति तर्हि यत् प्रायश्चित्तं क्रियते तत् सारस्वती इष्टि भवति। तो सारस्वतीम् इष्टिं ते कुर्वन्ति, तेन तस्य पापस्य अपनोदनं भवति। तर्हि किं करणीयम्? यद्यपि ये वैदिकाः भवन्ति व्याकरणं न्यूनमपि जानन्ति चेत् तथापि एवं भूतः तेषाम् अभ्यासः भवति। प्रायः अपशब्दाः तेषां मुखात् नैव निस्सरन्ति। वैदिकाः वेदशब्दान् एव ते उच्चरन्ति प्रायः, अथवा तत्र ये कल्पशब्दाः अर्थात् श्रौतयागशब्दाः, श्रौतसूत्रस्य ये शब्दाः तेऽपि तैः कण्ठीकृताः भवन्ति। एवं गह्यसूत्राणामपि स्वरूपं तैः कण्ठीकृतं भवति। प्रायः सर्वेऽपि ग्रन्थाः एवं भूताः ते कण्ठीकृत्यैव सर्वं विधानं कुर्वन्ति। प्रायः अपशब्दाः न निस्सरन्ति, किन्तु कदाचित् यतो हि संस्कृतमेव तत्र भाष्यते, तत्र भाष्यशब्दाः तत्र नोच्चार्यन्ते। अयमपि निर्बन्धः कश्चन वर्तते तत्र दर्शपूर्णादियागेषु। यतो दर्शपौर्णमासयागः अथ च प्रतिदिनम् अग्निहोत्रं तत्र चलत्येव। तो तस्मिन् समये अपशब्दाः न निस्सरन्तु एतस्य विषये प्रयत्नः भवति। किन्तु यदा व्याकरणस्य सम्यक् ज्ञानं नास्ति तर्हि यदा किञ्चिदपि
तत्र ध्यानम् उचितं न भवति चेत् तर्हि अपशब्दाः निस्सरन्त्येव। ते अपशब्दाः कदाचिदपि न निस्सरन्तु, एतस्य कृते किं करणीयम्? एतस्य विषये तत्र आचार्याः पतञ्जलयः कथयन्ति यत् प्रायश्चित्तीया भूम इत्यध्येयं व्याकरणम्। यदा व्याकरण सम्यक् ज्ञानं भवति, सम्यक् अभ्यासः भवति, प्रतिदिनं तादृशम् उच्चारणम् अस्माभिः विधीयते, तर्हि अनवधानेपि अपशब्दानां निस्सरणं न भवति, उच्चारणं न भवति इति तत्र अभ्यासेन तथा भवति। तथा ज्ञानमपि जायते। कदाचित् अपशब्दान् निस्सरन् पुनः तस्य संशोधनम् अस्माभिः कर्तुं शक्यते, यदा ज्ञानं नास्ति संशोधनं न भवितुमर्हति। इति कृत्वा व्याकरणस्य अध्ययनम् आवश्यकम्। तो यागकर्मणि अस्माकं तत्र अपशब्दोच्चारणेन ये दोषाः भवन्ति, तान् दोषान् अपनयितुम् अस्माभिः यः सारस्वती इष्टिः क्रियते, तो प्रायश्चित्त विधानमपि अपराधः एव। प्रायश्चित्त तत्र अपराधे सत्येव प्रायश्चित्तीयः वयं भवामः इति कृत्वा वयम् अपराधिनः न स्युः। अपराध अपनोदनाय सारस्वती इष्टिः अस्माभिः न कृता भवेत् इति कृत्वा तत्र व्याकरणस्य अध्ययनं करणीयम्। एवं रूपेण तत्र प्रतिपादनम् आचार्यैः करणीयम्। तात्पर्यं किं? व्यवहारेऽपि अस्माकं स्वरूपं साधुरूपं स्यात्, तत्रापि कश्चन दोषः अस्मासु न भवेत् इति कृत्वा एतादृशः विचारः अत्र दत्तः वर्तते। अधुना अग्रे तत्र स्वरूपं वर्तते दशम्यां पुत्रस्य एतस्य स्वरूपं कथम् आगतं प्रयोजनरूपेण? तदा तत्र गृह्यसूत्रे लिखितं वर्तते दशम्याम् उत्तरं कालं पुत्रस्य जातस्य नाम विदध्यात्। घोषवदाद्यन्तरस्थमवृद्धं त्रिपुरुषानूकम् अनरिप्रतिष्ठितं तद्धि प्रतिष्ठितं भवति। द्व्यक्षरं चतुरक्षरं वा नाम कृतं कुर्यान्न तद्धितम् एवं रूपेण प्रतिपादितम्। तत्र नाम विषये गृह्यसूत्रेषु प्रायः तत्र सम्यक्तया प्रतिपादितं वर्तते। तत्र यदा नामकरण संस्कारः भवति तदा 4 नामानि तत्र तस्य जातस्य पुत्रस्य क्रियन्ते। इष्टदेवता नाम, कुलदेवता नाम, मास देवता नाम, नक्षत्र नाम, व्यवहार नाम, पंचनामानि भवन्ति। 4 पंचनामानि भवन्ति। तो इष्टदेवता नाम इत्यनेन गणपतिः एवं नारायणः शिवः वा यस्य कस्यचित् इष्टदेवता भवति, तत्र इष्टदेवता नाम्ना तस्य नामकरणं भवति। यतो हि वंशपरम्परायां कश्चन इष्टदेवः समेषां तत्र निश्चितः भवति। एषा परम्परा भारतवर्षे वर्तते। कुत्रापि इष्टदेवतात्वेन शिवो वा भवति, नारायणो वा भवति, गणपतिः वा भवति, कदाचित् दुर्गा भवति, कदाचित् अन्य देवताः भवन्ति इति तत्र स्वरूपं भवति आराधदेव। एवं कुलदेवता अपि काचन भवति। कुलदेवता याः प्रसन्नार्थम् अपि कुलदेव नाम्ना एव तत्र कुलदेव विचारः भवति। एवमेव मासनाम 12 मासाः भवन्ति। 12 मासानां तत्र प्रत्येकं मासानां ते देवताः वर्तन्ते, तेषां तत्र भवति। मासनाम विषयेपि तत्र मासगणना तत्र मार्गशीर्षमासादपि क्रियते, चैत्रमासादपि क्रियते। तेषां विषये तत्र वसिष्ठस्मृतौ प्रतिपादितं वर्तते। कृष्णोऽनन्तो चितश्चक्री वैकुण्ठोऽथ जनार्दनः उपेन्द्रो यज्ञपुरुषो वासुदेवस्तथा हरि योगीशः पुण्डरीकाक्षो मासनामान्यनुक्रमात्। अर्थात कृष्ण, अनंत, अच्युत, चक्रधर, वैकुंठ, जनार्दन, उपेन्द्र, यज्ञपुरुष
वासुदेव हरि योगीश पुंडरीकाक्ष एतानि 12 नामानि तत्र भवन्ति। यदा कस्यचित् जन्म चैत्र मासे अभवत्, यतोहि अस्माभिः पूर्वम् उक्तं मासानां गणना मार्गशीर्षादपि भवति चैत्रादपि भवति। तो यदा मार्गशीर्षात् तत्र गणना क्रियते तो मार्गशीर्षः प्रथमः, पौषः द्वितीयः, माघः चतुर्थः, फाल्गुन मासः तत्र पंचमः चतुर्थः, एवं तत्र चैत्रमासः पंचमः भवति। अत्र नामक्रमे कृष्णः, अनन्तः, अच्युतः, चक्रधरः, वैकुंठः। तो पंचमः नाम वैकुंठः। यस्य चैत्रमासे तत्र मार्गशीर्षमासगणनायां चैत्रमासे यस्य तत्र पुत्रस्य जन्म भवति तस्य वैकुंठ इति नामधेयं स्यात् तत्र मासनाम। चेत् चैत्रमासात् गणना क्रियते तर्हि कृष्ण इति नाम स्यात्। एवं रूपेण तत्र मासगणना भवति। एवं नक्षत्रं नाम कस्यचित् नक्षत्रे तस्य जन्म भवति, कस्यचिदपि तत्रापि प्रथमचरणे, द्वितीयचरणे, तृतीयचरणे वा तस्य स्थितिर्भवति। तेन रूपेण अश्विनीवर्ण इत्यादि नक्षत्रेषु नक्षत्रनामनि तत्र यस्य मन्ये तत्र अश्विनी नक्षत्रे जन्म भवति चेत् चू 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 चे चोला अश्विनी इति रूपेण चू इति नाम्ना तस्य प्रथमचरणे इति नाम स्यात्, अथवा चे चू चे चे इति नाम्ना स्यात्। एवं रूपेण तत्र नक्षत्रं नाम भवति। व्यवहार नाम विषये एव वस्तुतः अयं विचारः वर्तते। व्यवहार नाम विषये एव यः दश तत्र यद् भाष्यकारैः अत्र गृह्यसूत्रस्य वाक्यं कथितं वर्तते। घोषपदाद्यन्तरस्थम् अवृद्धं त्रिपुरुषानुकम् अनरिप्रतिष्ठितम् तद्धि प्रतिष्ठितं भवति। द्व्यक्षरं चतुरक्षरं वा नाम कृतं कुर्यान्न तद्धितम्। तत्र पारस्कर गृह्यसूत्रेऽपि तथैव लिखितं वर्तते। दशम्याम् उत्थाय ब्राह्मणान् भोजयित्वा पिता नाम करोति। द्व्यक्षरं चतुरक्षरं वा घोषपदाद्यन्तरस्थं दीर्घाभिनिष्ठानं कृतं कुर्यान्न तद्धितम्। अयुजाक्षरमाकारान्तगुं स्त्रियैस्तद्धितम्। शर्म ब्राह्मणस्य ब्रह्मक्षत्रियस्य गुप्तेति वैश्यस्य। एवं रूपेण पारस्कर गृह्यसूत्रे सम्यक्तया प्रतिपादितं वर्तते। तत्र दशम्याम् उत्थाय अर्थात दशम्या तत्र अन्यत्र लिखितं दशम्याम् उत्तरस्य अर्थात एकादशेनि द्वादशेनि वा नाम कुर्यात्। प्रायः लोकेपि तत्र द्वादशेनि एतत् कर्म कुर्वन्ति। प्रायः तत्र बर्हो या बर्हि या एवं रूपेण तत्र लोके व्यवहारः वर्तते। तस्मिन् दिने तस्य जन्मोत्सवम् अपि कुर्वन्ति जनाः। एवं रूपेण तत्र लोकेपि तादृशः स्वरूपं वर्तते। द्व्यक्षरम् इति नाम स्यात्, चतुरक्षरं वा स्यात्। घोषपदादि अन्तः अन्तस्थम्। घोष इति कथनेन कस्य ज्ञानं स्यात्? संवार नाद घोष, हसा संवारा नादा घोषाश्च। तो संवार नाद घोष यत्नवन्तः ये शब्दाः सन्ति ते आदौ भवन्ति। एवं अन्तः अन्तस्थम्, अन्तस्य अन्तः शब्द अर्थात यावरल एते शब्दाः अन्तः मध्ये भवन्ति। एवं दीर्घाभिनिष्ठानम् तस्मिन् नामनि कश्चन एकः शब्दः दीर्घोऽपि स्यात्। सर्वे ह्रस्वाः एव न भवेयुः। दीर्घाभिनिष्ठानं कृतं कुर्यात् अर्थात कृदन्तं नाम स्यात्। यथा राम इति, कृष्ण इति, एवं बलराम इति तत्र कृतं कुर्यात्, न तद्धितं, तद्धित नाम न स्यात्। एतस्मात् विपरीतं वर्तते। स्त्रियाणां नाम अयुजाक्षरम् अर्थात तत्र युजाक्षरम् अर्थात तत्र
द्व्यक्षरम चतुरक्षरम वा नाम तत्र स्त्रीणाम न स्यात् तत्र त्र्यक्षरम पंचाक्षरम वा नाम स्यात् अथ च आकारान्तम इति कथनस्य तात्पर्य आकारान्त इति शब्दः तत्र आकारान्तः ईकारान्तो वा स्यात् आकारान्तं तद्धितं स्यात् तेषां नाम कृदन्तं न भवेत् अन्यत् तत्र भाष्ये कथितं वर्तते त्रिपुरुषानूकम् त्रिपुरुषाने अर्थात नामकरणे यो अधिकारी तस्य पिता तस्य यः त्रयः पुरुषाः तेषाम् अनुकरणं भवति तत्र एवं त्रिपुरुषानूकम् अनरिप्रतिष्ठितम् अर्थात तस्य सुतस्य नाम यत् क्रियते तन्नाम शत्रुपक्षे प्रतिष्ठितं न भवेत् तो अनरिप्रतिष्ठितम् एवं रूपेण नाम विधाने कश्चन विचारः अत्र समागतः तत्र एवं भूतं नामकरणं यद् वर्तते तत्र नामकरणं व्याकरण ज्ञानं विना कथं पिता कर्तुमर्हेत् अथवा अन्यः कश्चन या पुरोहितः सोऽपि कथं कर्तुमर्हेत् अयं शब्दः कृदन्तः वर्तते तद्धितान्तो वा वर्तते तत्र कृदन्तशब्दस्य ज्ञानं तद्धितान्तशब्दस्य ज्ञानं व्याकरण ज्ञानं विना संभवं नास्ति अस्मात् हेतोः नामकरण विषयेपि व्याकरणस्य ज्ञानम् अपेक्षितमेव वर्तते अन्यथा तस् ज्ञानं कथमपि न स्यात् नामकरण विषये सामर्थ्यमेव न स्यात् एवमेव अत्र विचारः भगवता भाष्यकारेण अत्र कृतं वर्तते अत्र त्रिपुरुषानूकम् इति वर्तते नूकम् इत्यत्र यः दीर्घः स अन्येषामपि दृश्यते इति सूत्रेण अत्र दीर्घः सञ्जातः अतएव अत्र आचार्यैः पतञ्जलिभिः कथितं न चान्तरेण व्याकरणं कृतः तद्धिता वा शक्या विज्ञातुम् व्याकरणाध्ययनं विना तत्र कृदन्त शब्दानां तद्धितान्त शब्दानां न ज्ञानं भवितुमर्हति इति कृत्वा अत्र व्याकरणस्य अध्ययनम् अपेक्षितं वर्तते स्त्रीणां तत्र नाम विधाने तत्र तद्धित ज्ञानम् आवश्यकं भवति पुरुष तत्र नराणाम् अर्थात् पुरुषाणां नाम विधाने तत्र कृदन्तानां ज्ञानम् आवश्यकं भवति यथा अस्माभिः यद्यपि तत्र पारस्करगृह्यसूत्रे आकारान्तम् अयुजाक्षरम् आकारान्तम् स्त्रियैः तद्धितम् इति लिखितं वर्तते किन्तु अन्यत्र आकारान्तम् इकारान्तम् ईकारान्तं वा स्त्रियाम् एवमपि तत्र पुराणेषु लिखितं वर्तते अर्थात् स्त्रियाणां नाम दीर्घाकारान्तं स्यात् ह्रस्व इकारान्तं स्यात् दीर्घ ईकारान्तं तो दीर्घ आकारान्तं दीर्घ ईकारान्तं ह्रस्व इकारान्तम् अपि स्यात् इति लिखितं वर्तते स्त्रीणां सुखोद्यमक्रूरं विस्पष्टार्थं मनोहरं मांगल्यं दीर्घवर्णान्त माशीर्वादभिधानवत् अर्थात तेषां यन्नामकरणं स्यात् स्त्रीणां सुखोद्यम अर्थात सुखपूर्वक यस्य उच्चारणं भवितुमर्हति अक्रूरं तत्र कोमलं स्वरूपं स्यात् तत्र क्रूरं स्वरूपं न स्यात् विस्पष्टार्थं यस्य अर्थः अतीव स्पष्टः भवेत् मनोहरः भवेत् मांगल्यकारी भवेत् दीर्घवर्णान्त भवेत् आशीर्वादाभिधानवत् अत्र आशीर्वाचन कथन स्वरूपं तस्य स्वरूपं स्यात् एवं रूपेण तत्र वर्तते अपि च तत्रापि लिखितम् अस्ति नर्क्षवृक्ष नदीनाम्नि नान्त्य पर्वतनामिकां न पक्ष्य
न पक्ष्यै प्रेक्षनाम्नी च न च भीषणनामिकाम् मनुस्मृतौ कथितं वर्तते। अर्थात नक्षत्रवाची, वृक्षवाची, नदीवाची, म्लेच्छवाची, पर्वतवाची, पक्षीवाची, सर्पवाची, दूत या दासीवाची यह नाम तत्नामकरण न स्यात्, स नाम भयानकोऽपि न स्यात्, सौभाग्यकरं नाम स्यात्। अत्र एतस्मिन् विषये तत्र कानिचित् नामानि दत्तानि सन्ति, यथा गौरी, काली, उमा, भद्रा, दुर्गा, कांति, सरस्वती, मंगला, वैष्णवी, लक्ष्मी, शिवा, नारायणी एवं रूपेण तत्र तेषां मास नाम विषये क्रमः कश्चन कथितः वर्तते। यतोहि तेषामपि मास नाम भवति, तो मास नाम किं स्यात्? यतोहि तत्र विष्णुनामनि तत्र मास नाम दत्तं पूर्वमासीत्। स्त्रीणां नाम विषये तत्र भगवत्याः दुर्गायाः नामानि अत्र दत्तानि सन्ति। गौरी, काली, उमा, भद्रा, दुर्गा, कांति, सरस्वती, मंगला, वैष्णवी, लक्ष्मी, शिवा, नारायणी क्रमात् मार्ग तृतीयावारभ्य पूर्वोक्तं लभते फलम् एवं रूपेण तत्र देवी पुराणे एतस्य व्याख्यानं तत्र संजातं वर्तते। यथा अस्माभिः पूर्वं कथितम् आसीत् यत् दशम्याम् उत्तरस्य अर्थात् एकादशनि द्वादशने वा नाम पिता कुर्यात् एवं रूपेण तत्र लिखितं वर्तते। अत्रैव मदन रत्ने महर्षि बृहस्पति प्रतिपादयति द्वादशे दशमे वापि जन्मतोऽपि त्रयोदशे षोडशे विंशतौ चैव द्वात्रिंशे वर्णतः क्रमात्, अर्थात् वर्णक्रमेण तत्र लिखितं भवति। ब्राह्मणानां नामकरणं तत्र एकादशेन्हि द्वादशेन्हि वा, क्षत्रियः त्रयोदशेन्हि, वैश्यः तत्र षोडशेन्हि, शूद्रः तत्र विंशे द्वात्रिंशे वा दिवसे तत्र नामकरणं कुर्यात् इति बृहस्पतिः भवति। तो एवं नामकरणस्य विशिष्टं तत्र विधानं यः वर्तते तस्मिन् विषये आचार्याः तत्र भगवान् पतञ्जलिः सम्यक्तया प्रतिपादितं। व्याकरणज्ञानं विना तज्ज्ञानं सम्भवं नास्ति। सम्यक्तया तस्य विधानं वयं न कर्तुं शक्नुमः इति कृत्वा तत्र नामकरणविषयेपि अस्माकं तत्र व्याकरणज्ञानम् अतीव आवश्यकं वर्तते। अतएव तत्र व्याकरणस्य अध्ययनं सम्यक्तया अस्माभिः सर्वैः करणीयम्। एवं रूपेण तत्र प्रयोजनं भगवता भाष्यकारेण अत्र प्रदत्तम्। तस्मिन् विषये व्याख्यानं जातम्। अधिकं व्याख्यानस्य कृते तत्र कालः सम्पूर्तं नास्ति, अतएव अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।